पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्ये एषु विश्वताः अप्तस्ततनूर्नतधामो अश्नुते श्रुता स यद्वां तत्तस्तमाशत इति श्रुतिः तप्तमुद्राणां धारणविषये किं प्रमाणम् इति प्रश्ने जाते। तत्र श्रुतिः प्रमाणं स्मृतिः वर्तते, पुराणवाक्यं वर्तते इति तत्र प्रमाणवाक्यानि उदाहृतानि। तत्र आरम्भे एव उक्तं पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषु विश्वताः अतप्ततनूः न तदामो अश्नुते श्रुतास इद्वहं तस्तत् समाशत इति वाक्यं प्रमाणम् इति उक्तम्। अस्य अर्थः उक्तं, हे ब्रह्मणस्पते चतुर्मुखस्य पतिः पालकः हे विष्णो इत्यर्थः। हे विष्णो ते विततं प्रभुः त्वं विश्वतः सर्वेषां गात्राणि पर्येषि व्याप्नोषि। अर्थात् सर्वेषु पदार्थेषु अंतर्यामी रूपेण भवान् तिष्ठति इत्यर्थः। तादृशस्य तदेव उक्तं प्रभुः गात्राणि विश्वतः गात्राणि प्रभुः त्वं विश्वतः गात्राणि पर्येषि। अस्यार्थः विश्वे विद्यमानानां सर्वेषां प्राणिनां पक्षिणां मृगाणां गात्राणि अर्थात् शरीराणि पर्येषि व्याप्नोषि। तत्र तत्र अंतर्यामी रूपेण भवान् वर्तते, त्वं वर्तसे इत्यर्थः। तादृशस्य ते बृहस्पते ते पवित्रं विततं पवित्रं सुदर्शनचक्रं विततम् इति उक्तम्। अत्र पवित्रशब्दः कः इति एतत् सर्वं गतकक्षायाम् अस्माभिः उक्तं। पवित्रं चरणं नेमिः हरिश्चक्रं सुदर्शनं सहस्रारं प्राकृतघ्नं लोकद्वारं महोजसं नामानि विष्णुचक्रस्य पर्यायेण निबोध मे इति बहुलप्रयोगदर्शनात् तत्र पवित्रशब्दस्य सुदर्शनचक्रे रूढिः इति ज्ञातव्यम्। अनन्तरं योगः वर्तते वा इत्यस्य वर्तते योगोऽपि पविः वज्रं कुलिशं विदुरं पविः इत्यभिधानात् तदपि त्रायते इति वा तस्मात् त्रायत इति वा अप्यक्षरसाम्यान् निर्ब्रूयातिति न्यायेन पालकेन विष्णुना त्रायते इत्यादि अनेकार्थानुस्यूतेः। एवञ्च तत् सुदर्शनं विततं भुवनेषु व्याप्तम्। अस्य अर्थः कः इति चेत् योगः वर्तते वा वर्तते। तस्य कथं योगः इति चेत् पवित्रम् इत्यस्य पवेः त्रायते इति पवित्रम्, अथवा पवित्रं नाम आयुधानाम् अहं वज्रम् इति भगवद्गीतायां श्रीकृष्णः उक्तवान्। अर्थात् परमात्मनः श्रीकृष्णस्य विशेषसन्निधानं वज्रायुधे वर्तते। वज्रायुधादपि परमात्मनः सुदर्शनचक्रम् अत्यन्तं श्रेष्ठम् इति अस्माभिः विज्ञातव्यम्। पवेः त्रायते इति पवित्रम्, वज्रायुधादपि अर्थात् यदा कदाचित् अस्माकं वज्रायुधस्य सकाशात् यदि भयं भवति तर्हि अस्माभिः विष्णुः तोषणीयः। तदा प्रसन्नः विष्णुः किं करोति, स्वकरस्थ सुदर्शनचक्रं सः प्रेरयति। सुदर्शनचक्रं किं करोति, वज्रायुधादपि अस्माकं रक्षणं करोति। अतः भागवतेऽपि यदा तत्र असुरः यदा सः कृत्रिम शक्तिं प्रयुक्तवान् तस्य नाशनार्थं श्रीकृष्णः सुदर्शनचक्रं प्रयुक्तवान् इति उक्तम्। एवञ्च सुदर्शनचक्रप्रयोगेन
ಸರ್ವೇಷಾಂ ಭೂತಾನಾಂ ಪಿಶಾಚೀನಾಂ ಅಥವಾ ದುಷ್ಟಶಕ್ತೀನಾಂ ಸಮೇಷಾಂ ನಾಶಃ ಭವತಿ. ಅತಃ ಏವ ದಕ್ಷಿಣಪ್ರಾಂತೆ ಅಸ್ಮಾಸು ಸರ್ವತ್ರಾಪಿ ಸುದರ್ಶನಯಾಗಃ ಇತಿ ವರ್ತತೆ. अतः सुदर्शनचक्रं स्वीकृत्य अर्थात् तद्विषयकयागः क्रियते. तेन किं भवति? यद्यद्भूतं यद्यद्वर्तते पिशाचम् अथवा अन्यद्भूतानि वा तेषाम् उपद्रवः यदि भवति तस्मादस्माकं रक्षणम् उपलभ्यते. तदेव उक्तं पवेः त्रायते इति पवित्रं. वज्रायुधात् यदि परमात्मना भक्तानां यदि प्रतिबन्धः भवति, क्लेशः यदि भवति, तर्हि सुदर्शनचक्रं तस्मादपि अस्मान् रक्षति इति आयुधेषु यद्यपि श्रेष्ठत्वं वज्रायुधस्य इति तत्र उक्तं, विशेषसन्निधानं विभूतिरूपं तत्र वर्तते. तस्मादपि यदि अस्माकं प्रतिबन्धः क्लेशः यदि भवति तर्हि तत्र सुदर्शनचक्रं यदा प्रयुङ्क्ते भगवान् विष्णुः तेन अस्माकं पालनं भवति. अर्थात् वज्रायुधसकाशात् समुत्पन्नं भयं निवारयति इत्यर्थः. अथवा एवमपि वक्तुं शक्यते, पावित्रम् इति वर्तते. पा इत्यस्य पालकः इत्यर्थः. कः? विष्णुः. त्रम् इत्यस्य त्रायते इत्यर्थः. अस्माकं जगत्पालकः यः विष्णुः वर्तते सः विष्णुः विष्णुना त्रायते रक्षति इत्यर्थः. एवञ्च विष्णुना अर्थात् अनया व्युत्पत्त्या सर्वजगद्रक्षकः विष्णुः विशेषरूपेण सुदर्शनचक्रे स्थित्वा तद्भक्तानां ये उपद्रवकारिणः भवन्ति तान् अपि निगृह्णाति इति तत्र सुदर्शनचक्रद्वारा भक्तान् सह रक्षति इत्यर्थः अस्माकम् उपलभ्यते. एवञ्च अयमर्थः कथम् उपलभ्यते? पा इत्यस्य अस्माभिः किम् उक्तं? पालकः. वि इत्यस्य विष्णुः इत्यर्थः. एवं कथं वा वक्तुं शक्यते इति चेत् तत्र अक्षरसाम्यात् निर्भ्रूयात् इति निरुक्तवचनं वर्तते. अतः इदानीम् एकेन अक्षरेणैव तेन अक्षरेण यानि पदानि भवन्ति तेषां पदानामपि ग्रहणं कर्तुं शक्यते इति निरुक्तवचनं वर्तते. अतः पवित्रम् इत्यत्र पा इत्यस्य पालकः इति शब्दं स्वीकर्तुं शक्यते. वि इत्यस्य वि इत्यनेन यद्यपि वि शब्दस्य विष्णुः इति एकाक्षरकोशे वर्तते तथापि विकारेण वि इति विकारेण प्रारम्भः भवति विष्णुः. अतः विष्णुं स्वीकर्तुं शक्यते इत्यर्थः. अतः त्र इत्यस्य त्राणम् इत्यर्थः. अपि अक्षरसाम्यात् निर्भ्रूयात् इति निरुक्तवचनं वर्तते. एतत् अस्माभिः वारं वारं स्मर्तव्यम्. एतद् अतीव मुख्यं भवति. अतः मनसि अपि अक्षरसाम्यात् निर्भ्रूयात् एतत् मनसि स्थापनीयम्. अत एव इदानीं जयतीर्थ इति वर्तते. जयतीर्थ इति जयतीर्थ इत्यत्र ज इत्यनेन जयः इत्यर्थः. ति इत्यनेन तिमिरम् इत्यर्थः इति अर्थः अस्माभिः गृह्यते. कथं गृह्यते इति चेत् अपि अक्षरसाम्यात् निर्भ्रूयात् इति निरुक्तवचनं वर्तते. अतः अनेन अक्षरेण ये शब्दाः प्रवृत्ताः भवन्ति तान् शब्दानपि स्वीकृत्य अर्थकथने दोषो न भवति इति निरुक्तिवचनं वर्तते. अतः एवं स्वीकृतम् इति उक्तम्. एवञ्च
पवित्रशब्दस्य अनेके अर्थाः योगादपि अनेके अर्थाः उद्भवन्ति। यद्वा विशिष्टेषु विष्णुभक्तेषु व्याप्तं न तु अशिष्टेषु अभक्तेषु एतदुच्यते। तत्र पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्र आणिपर्ये च विश्वताः इति उक्तं। ते पवित्रं विततम् इति उक्तं। विततम् इत्यस्य व्याप्तं विष्णुभक्तेषु व्याप्तम् इति अर्थः अस्माभिः कथितः। इदानीम् उच्यते विततम् इत्यत्र वि इत्यस्य विशिष्टाः अर्थात् केन वैशिष्ट्यं किं कथं केन विशिष्टाः इति चेत् ज्ञानभक्तिवैराग्यसम्पन्नाः विशिष्टाः ये भक्ताः सन्ति तेषु विशिष्टेषु विततम् इत्यस्य विशिष्टेषु ज्ञानभक्तिवैराग्ययुक्तेषु भक्तेषु ततं व्याप्तम् इत्यर्थः। एवञ्च अधिकारसम्पन्नाः ये विष्णुभक्ताः सन्ति तेषु श्रीहरेः सुदर्शनचक्रस्य विशेषसन्निधानं वर्तते। विततम् इत्यस्य अयमर्थः। विशिष्टविष्णुभक्तेषु ततं व्याप्तं किं व्याप्तं सुदर्शनचक्रं व्याप्तं वर्तते अर्थात् सुदर्शनचक्रस्य सन्निधानमस्ति इत्यर्थः। एतद् मनसि स्थापनीयम्। एतदपि अत्यन्तं मुख्यं भवति, प्रधानं भवति। कुतः इति चेत् अस्माभिः अन्यस्मात् यदा अस्माकं भीतिर्भवति, भयं भवति, अस्माभिः किं करणीयम्? सुदर्शनचक्रस्य ध्यानं करणीयम् इति उक्तम्। तदेकत्र तिष्ठतु। इदानीं विततम् इति शब्देन एतदस्माकं ज्ञायते। यदा अस्माकम् अन्यस्मात् महद्भयं यदि उपगच्छति, महद्भयं प्राप्यते, तदानीम् अस्माभिः किं करणीयम् इति चेत् ये विष्णुभक्ताः सन्ति तेषां शरणं गन्तव्यम्। तेषां सन्निधानं प्रति अस्माभिः गन्तव्यम्। तेषां नमस्कारः करणीयः। ते किं कुर्वन्ति? नैव तव किमपि न भवति, तस्मात् भयात् भवान् मुक्तो भवति, चिन्तां मा कुरु इति ते आशीर्वादं प्रकटयन्ति। प्रसन्नाः विष्णुभक्ताः आशीर्वादं प्रयच्छन्ति। तेन किं भवति? अस्माकं यद् भयं समुत्पन्नं तद् भयं नष्टं भवति। कथं नष्टं भवति इति चेत् तत्र सुदर्शनचक्रं वर्तते। कुत्र वर्तते सुदर्शनचक्रं? विततम् इति तदेव उक्तम्। विशिष्टेषु विष्णुभक्तेषु इदं पवित्रम् अर्थात् सुदर्शनचक्रं ततं व्याप्तं। विष्णुभक्तेषु विशेषरूपेण सुदर्शनचक्रस्य सन्निधानम् अस्ति। अतः किं भवति? ये हरिभक्ताः सन्ति, विष्णुभक्ताः सन्ति, तेषां यदि शरणं गच्छामः वयं, तर्हि अन्यस्माद् या भीतिरहि समुत्पन्ना सा भीतिः विनष्टा भवति। यतः विष्णुभक्ताः सन्ति, तेषु सुदर्शनचक्रस्य सन्निधानमस्ति। अतः सुदर्शनचक्रं किं करोति? तन्नाशयति, कष्टं नाशयति, क्लेशं दूरोत्सारणं करोति इत्यर्थः। अतः एतदपि अस्माभिः चिन्तनीयम्। अतः न तु अशिष्टेषु अभक्तेषु, तदेव उक्तं। विष्णुभक्ताः ये न भवन्ति तेषु सुदर्शनचक्रस्य सन्निधानं न भवति। अत एव भुजयोर्मध्ये चक्रशङ्कादीनां धारणं क्रियते। यैः चक्रस्य शङ्खस्य च भुजमूलयोः स्थापनं ये कुर्वन्ति
तेषु सदर्शनचक्रस्य विशेषसन्निधानं भवति। तेषां समाश्रयणेन अन्येषां भीतिरपि अपहृता भवति। सुदर्शनचक्रस्य विद्यमानत्वात् तदेव पुनः अन्यदा कदाचित् मया उक्तम्। एतत् पुनः स्मर्यते इदानीं तत् वदामि। ग्रहणकालः भवति। ग्रहणकाले अस्माकम् अयं सम्प्रदायः वर्तते। सूर्यग्रहणं वा भवतु चन्द्रग्रहणं वा भवतु, ग्रहणसमये अस्माभिः दानं विशेषरूपेण ब्राह्मणानां कृते दानं देयम् इति वर्तते। अस्माकं दोषपरिहारार्थं दानं देयम्। कुतः दानं तदानीं दातव्यम्? पूर्वं किं कुर्वन्ति स्म राजानः? यदा ग्रहणकालः भवति तस्मिन् समये समुद्रतीरं गत्वा तत्र स्नानादिकं विधाय तत्र ब्राह्मणान् आहूय देवस्थानस्य अधिपतीन् आहूय अथवा अन्यान् भक्तान् सर्वान् आहूय तस्मिन्नेव समये तत्प्रसङ्गे एव ग्रहणप्रसङ्गे एव विशेषरूपेण ग्रामादीनां दानं कुर्वन्ति स्म। शासनेषु तदेव उल्लिख्यते। ग्रहणकाले अस्मै ब्राह्मणाय इदं नगरं दत्तं वर्तते राज्ञा इति लिखितमस्ति शासनं। देवस्थानस्य कृते अयं ग्रामः राज्ञा दत्तः ग्रहणसमये इत्येव तत्र तत्र शासनेषु अस्माकम् उपलभ्यते। एवञ्च ग्रहणसमयः ग्रहणकालः अत्यन्तं पूतं पवित्रं पुण्यं विशेषरूपेण पुण्यमागच्छति। अतः ग्रहणकाले दानं करणीयं विशेषरूपेण। यत्किञ्चित् दीयते तदानीं तस्य फलं सहस्राधिकं भवति इति निर्णयशास्त्रेषु तत्र तत्र उक्तं वर्तते। एतत् कुतः? ग्रहणसमयः शुद्धसमयः पर्वकालः पुण्यसमयः इति कुतः? राहुः किं करोति? सूर्यं चन्द्रं वा ग्रसितुं तदानीं प्रवृत्तो भवति किल। एवञ्च अयं कालः पुण्यकालः कथं भवति इति विचार्य भागवत पंचमस्कन्धे एतदुक्तं वर्तते। यदा राहुः अथवा केतुः सूर्यचन्द्रौ ग्रहीतुं यदा प्रवृत्तौ भवतः तदानीं तेषां नाशाय साक्षात् तदानीं विष्णोः करस्थितं सुदर्शनचक्रम् आगमिष्यति। तद्भीताः सन्तः केतुः तद्भीताः सन्तः केतवः अपगच्छन्ति इति उक्तम्। एवञ्च यदा सुदर्शनचक्रम् आगच्छति तदानीं सः समयः पुण्यसमयः पुण्यकालः इत्युच्यते। अत एव तत्समये विशेषरूपेण दानं करणीयं। यदि यत्किञ्चित् दीयते 10 रूप्यकं यदि दीयते तर्हि सहस्ररूप्यकदानेन यत्फलं भवति, यत्पुण्यं सम्पाद्यते, यत्पुण्यम् उपलभ्यते तत्पुण्यं 10 रूप्यकदानेनापि सिद्ध्यति इति तदुक्तं। पुण्यकालत्वं कुतः ग्रहणकालस्य इति चेत् तदानीं सुदर्शनचक्रमागच्छति दैत्यान् संहर्तुं। यदा यदा सुदर्शनचक्रस्य अवतरणं भवति तदानीं पुण्यकालः इति शास्त्रेषु भागवते उक्तम्। अत एव एतदुच्यते सुदर्शनचक्रं ब्राह्मणेषु विशेषरूपेण विष्णुभक्तेषु ब्राह्मणः एव भवितुम् अर्हति इति नास्ति नियमः। अत्र यः विष्णुभक्तः वर्तते जातिः नैव परीक्ष्यते। अत्र यः विष्णुभक्तः वर्तते कृष्णभक्तः यः वर्तते
तस्मिन् पुनः विशेषरूपेण तदेव उक्तं विशिष्टेषु ज्ञानवैराग्यादिसम्पन्नेषु विष्णुभक्तेषु इदं सुदर्शनचक्रं ततं व्याप्तम् इति उक्तम्। एवञ्च यत्र विष्णुभक्ताः सन्ति ज्ञानवैराग्यसम्पन्नाः विष्णुभक्ताः सन्ति तत्र साक्षात् सुदर्शनचक्रं वर्तते इत्येव अर्थः। अतः यदा भीतिः समुत्पन्ना भवति अस्माकं तदानीं सुदर्शनचक्रस्य यथा शरणं गच्छामः तद्वदेव विष्णुभक्तानां पादाश्रयणमपि करणीयं तेन अस्माकं भीतिः अपहृता भवति इत्यर्थः। अतः एव विततम् इति शब्दस्य एतावत् महत्त्वं वर्तते। एवं विधेन अग्नितप्तेन चक्रेण अतप्ततनोः असन्तप्तशरीरः यस्य शरीरं सुदर्शनचक्रेण तप्तं न भवति सः अतप्ततनुः अतप्तशरीरः भवति। अत्र अतप्त इत्यनेन प्रकृतिभूत तपश्शब्देन दाह एव उच्यते न चान्द्रायणादिकम्। अत्र व्रतम् अत्र तप्तशब्देन नोक्तं किन्तु तप्तम् इत्यस्य दाहः एव अत्र उच्यते। एवञ्च तप्त इति शब्दस्य प्रकृति तपसन्तापे इति वर्तते धातुः। तपधातुः तपस् तापं वदति। तापो नाम अग्नितप्त सुदर्शनचक्रेण यः दाहः भवति सः दाहः एव अत्र स्वीकरणीयः न पुनः चान्द्रायणादि व्रतरूप तापः अत्र न इत्युच्यते। यतः उत्तरत्र चान्द्रायणकृच्छ्रादिरूपम् इति कुत्रापि तापशब्दं स्वीकृत्य एतद् न विवृतम्। अतः अतप्त इत्यत्र तापो नाम तत् दाहः इत्येव अर्थः। एवञ्च तदुच्यते इदानीम् अतप्ततनूर्नतदामो अश्नुते इति वर्तते। यस्य शरीरं दाहेन तप्तं न भवति सः अतप्तशरीरो भवति। एवञ्च श्रुतास इद्वहं तद् न चान्द्रायणादिकं तदनुभवादनात् श्रुतास इत्यस्य सम्बन्धित्वेन निर्देशाच्च। अपि च श्रुतासः इति उत्तरत्र पदं वर्तते तेन साकम् अस्य सम्बन्धः कृतः। श्रुतासः इत्यस्य अर्थः कः? श्रुतासः इत्यस्य पाकतां सम्पन्नाः इत्यर्थः। एवञ्च पाकङ्गताः इत्यर्थः। पाकः कदा भवति? दाहे सति पाकः भवति। चान्द्रायणादिषु व्रतानुष्ठानेन पाकः इति नार्थः अत्र। अतः श्रुतासः इति शब्दस्य पाकं गताः इत्यर्थः। एवञ्च श्रुति इति वर्तते। श्रुतासः इत्यत्र श्रुति श्रापाके इति धातुः। श्रापाके इति धातुः तस्य धातोः श्रुतं पाके इति सूत्रेण श्रु इति विकारः निपात्यते। अतः श्रुतासः इति भवति रूपम्। अतः श्रुतासः इत्यस्य अर्थः कः? ये पक्ताः पक्वताङ्गताः पक्ताः इत्यर्थः। अर्थात् दाहविशिष्टाः इत्यर्थः। अतः अत्र पुनः तप्ताः इत्यस्यापि तप्तशब्दस्य दाहः इत्येव तपशब्दस्य दाह इत्येव अर्थः न पुनः चान्द्रायणव्रतम् इत्यर्थः। अतएव आमः इति वर्तते। आमः इत्यस्य अदग्धपातकः इत्यर्थः। तत् नाश्नुते तत्
प्रसिद्धं मोक्षसुखविशेषं तच्छब्दवाच्यं विष्णुं वा तच्छब्दस्य विष्णुवाचकत्वं च तदिति वा एतस्य महतो भूतस्य नाम भवति इति श्रुतौ ततिति शब्दस्य महतो भूतस्य नाम भवति इति श्रुतौ उक्तम् अतः तत् इति शब्दस्य विष्णुवाचकत्वं प्रसिद्धम् एवञ्च तत् नाश्नुते तत् प्रसिद्धं मोक्षसुखविशेषं नाश्नुते इति एकः अर्थः तत् तत्शब्दस्य विष्णुवाचकत्वं वर्तते तत् नाश्नुते विष्णुं नाश्नुते इत्यर्थः अत्र महद्भूतं विष्णुरेव एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकतः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इत्यत्रापि महद्भूतं किं महद्भूतं विष्णुरेव महद्भूतम् इति उक्तम् नाश्नुते न प्राप्नोति इत्यर्थः एवञ्च अस्याः श्रुतेः अयमर्थः पवित्रं ते विदातं ब्रह्मणस्पते प्रभुर्गात्र आणिपर्ये विश्वताः अतप्ततनूर्न तदामो अश्नुते अतप्ततनुः यः अतप्तशरीरः सुदर्शनचक्रेण तप्तशरीरः यः न भवति अतप्ततनुः सः भवति अतप्ततनुर्न तदामो अश्नुते श्रुतासः इद्वहं तत्तस्तमाशत इति उक्तम् तत्र अतः अमः आमः इत्यस्य अपक्वाः इत्यर्थः प्रकृते पापानि भस्मीकृत्य ये नाशं न कुर्वन्ति ते पुनः आमः इत्युच्यन्ते तत् नाश्नुते तत् इत्यस्य प्रसिद्धमोक्षसुखविशेषं सर्वत्र व्याप्त विष्णुं नाश्नुते नैव प्राप्नुवन्ति इत्यर्थः एवञ्च अस्माकं शरीरं वर्षे संवत्सरे एकदापि अस्माकं शरीरं विष्णुचक्रेण तप्तं भवेत् वैष्णवानाम् एतत् अत्यावश्यकम् अतः अन्यत्रापि एतदुक्तं तापः पुण्ड्रः मन्त्रः नाम इत्यादि पञ्च यत्र विद्यन्ते तदानीं सः वैष्णवो भवति इति उक्तम् अतः तापः भवेत् दाहः अस्माकं भवेत् तप्तसुदर्शनचक्रेण अस्माकं शरीरे भुजयो मूलयोर्मध्ये तत्र चिह्नानि भवेदेव इति अत्र तात्पर्यम् हरये नमः श्रीकृष्णार्पणमस्तु